शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। अध्यात्म पथ प्रदर्शकेभ्यः वेदांत सिद्धांत निरुक्तादि विषयाणां जनमनस्सु संचारकेभ्यः आचार्येभ्यः नमः पुरस्सरम्। अयि वार्तावली दर्शकाः स्वीकुर्वन्तु मम प्रणमाञ्जलयः। अहमस्मि नीतीश भारद्वाजः, मया च सह अस्ति मम सहयोगी गवीश द्विवेदी। सादरं नमस्कारं मत्पक्षतः अपि स्वीकुर्वन्तु समाराधकाः समीक्षकाः। वार्तावल्याः नवाङ्कं समादाय नवविस्ताराय च पुनः समागताः वयम्। अद्यतने कार्यक्रमे किमस्ति विशिष्टम् इति ज्ञानात् प्राग् आदौ सुभाषितं शृणुमः। न कालतो म्रियते जायते वा, न कालतो व्याहरते च बालः, न कालतो यौवनमभ्युपैति, न कालतो रोहति बीजमुक्तम्। साधारणतः बालक समय पूर्व न जन्म लेता है, न मरता है और न असमय बोलता ही है। इसी तरह बिना समय के युवा अवस्था नहीं आती और बिना समय के बोया हुआ बीज भी नहीं उगता। वस्तुतः संसार में सब कुछ समय से होता है, अतः अपने समय की प्रतीक्षा करना ही श्रेयस्कर है। Usually a child is neither born nor dies before the right time, nor does he speak at the wrong time. Similarly, youth does not come without time, and a seed sown without time also does not grow. In fact, everything in the world happens with time. Hence, it is better to wait for one's own time. दर्शकाः, यथा सुवचनानां सन्धारणं बोधयति अस्मदीया चिन्तनधारा, तथैव सदैव सञ्चरण महत्त्वमपि बोधयति एषा। अत एव तु वार्तावली कार्यक्रमे वयं सुवचनस्य अनन्तरं सञ्चरणबोधकं प्रवाहि वार्ता प्रभागमेव प्रस्तुमः। ऐषमः लोकसभा निर्वाचनस्य अवशिष्टेभ्यः चरणेभ्यः प्रचाराभियानं सवेगं समाचर्यमाणमस्ति। अत्रान्तरे भाजपेति दलस्य वरिष्ठः नेता प्रधानमन्त्री च नरेन्द्र मोदी अथ अन्ये अपि दलस्य वरिष्ठाः नेतारः देशस्य विभिन्नभागेषु स्वदलपक्षे जनमतं प्राप्तुं प्रचारं समाचरन्ति। ऐषमः लोकसभा निर्वाचनमालक्ष्य विपक्षिदलानि अपि सवेगं प्रचारे संलग्नानि सन्ति। अत्र क्रमे कांग्रेस दलीयः शीर्षनेता राहुल गान्धिः, कांग्रेस दलीय महासचिव पदासीना प्रियंका गान्धिः, बसपा दल प्रमुखा मायावती, समाजवादी पार्टी दलस्य राष्ट्रीय अध्यक्षः अखिलेश यादवः अथ अनेके नेतारः मतदातृवर्गम् आक्रष्टुं सर्वात्मना प्रयतन्ते। राष्ट्रपति पदासीना द्रौपदी मुर्मुः कला, सामाजिक कार्य, विज्ञानाभियांत्रिकी, व्यापारोद्योग, चिकित्सा, साहित्य, शिक्षा, क्रीडा इत्यादिषु विविध क्षेत्रेषु पद्म विभूषण, पद्मभूषण, पद्मश्री रूपान् आहत्य 67 पुरस्कारान् प्रदत्तवती। अत्रान्तरे डॉक्टर वैजयंती माला बाली अथ तेलुगु चलच्चित्र अभिनेता कोनिडेला चिरंजीवी इत्येताभ्यां पद्म विभूषणालङ्करणम् आप्तम्। प्रधानमन्त्रिणः आर्थिक परामर्श परिषदा प्रकाशितं प्रतिवेदनानुसारं भारते मुस्लिम धर्मावलम्बिनां जनसंख्या जवीयस्य गत्या समेधिता। हिन्दू धर्मावलम्बिनां जनसंख्या तावत् अल्पमिता समङ्किता। अक्षय तृतीयायाः शुभे अवसरे उत्तराखण्डे स्थितस्य विश्वप्रसिद्धस्य बाबा केदारनाथ धाम्नः गंगोत्री यमुनोत्री धाम्नोः च द्वाराणि वैदिक मन्त्रोच्चार पुरस्सरम् उद्घाटितानि जातानि। एतेन सममेव श्रद्धालूनां कृते उत्तराखण्डस्य चतुर्धाम्नां यात्रा अपि आरब्धा। आचार्य शंकर प्रकटोत्सव दिनम् उपलक्ष्य मध्यप्रदेशस्य ओंकारेश्वर स्थले स्थिते एकात्मधाम इत्यत्र पञ्चदिवसीयम् एकात्म पर्व आयोज्यमानमस्ति, यत्र सकलदेशेभ्यः समागतैः पूजनीय सत्पुरुषैः आर्षचिन्तकैः च सारस्वत प्रबोधनं शाङ्कर भाष्य पारायणादिकं च अनुष्ठीयन्ते। नीतीश, सद्यः प्रसारितासु वार्तासु आयोज्यमानम् आचार्य शंकर प्रकटोत्सवमालक्ष्य एकात्म पर्वणः वार्ता अपि प्रसारितं गता। प्रियदर्शकाः, भारतदेशे मनीषिभिः भिन्न भिन्न प्रकारैः आध्यात्मिक परंपरा वर्णितास्ति। तत्र अध्यात्मरिक्थवैशिष्ट्य परिचायकस्य अद्वैत वेदान्ताधारभूतस्य आदिशंकराचार्यस्य काहि कथा। शिवाहम्। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। निःसंशयं वेदोपनिषत्सु किं वा श्रुतिस्मृतिग्रन्थेषु यथा पूर्वं प्रतिपादितम् अद्वैतवादम् एकात्मवादमेव शङ्करावतारभूतः सनातनधर्मसमुत्थापकः आदिशङ्कराचार्यः विशदैय उदात्तरीत्या पुनः प्रतिष्ठापितवान्। तार्किकसूक्ष्मतायाः शिरोमणेः आचार्यस्य शङ्करस्य अद्वितीय दर्शनसिद्धान्तः नूनं सर्वान् तोषयति, प्रबोधयति, परिप्रेरयति च आध्यात्मिकसमुन्नत्यर्थम्। शङ्करप्रतिपादितम् अद्वैतमाहात्म्यं सांस्कृतिकसमन्वयसाधनेन सह अपि अवगन्तुं शक्यते। श्रुतीनां स्मृतीनां पुराणानां सांस्कृतिक आध्यात्मिक ज्ञान परंपरायाः भारतीयायाः समन्वयः तैः स्वकीय अद्वैत वेदांत सिद्धांतेन संस्थापितः। यत्र खलु कस्यापि संप्रदायस्य कस्याः अपि उपासना पद्धतेः सांस्कृतिक सिद्धान्तानां परस्पर विरोधो न भवति। वस्तुतः शङ्कराचार्यस्य सांस्कृतिकसमन्वयसाधनं हि तात्कालिकं तदीय ज्ञानवैदग्ध्येन यथावर्गं भाषाप्रयोगप्रावीण्येन अपि परिपूरितं द्रष्टुं शक्यते। एतैः स्वसाहित्यं त्रिप्रकारं विरचितं। ये उत्तमाधिकारिणः, ये अत्यन्तं बुद्धिशालिनः भवन्ति, तेषां कृते भाष्यग्रन्थाः लिखिताः। प्रस्थानत्रये भाष्यं तैः रचितम्, उपनिषद्भाष्यं, गीताभाष्यं, ब्रह्मसूत्रभाष्यं रचितं। ये मध्यम अधिकारिणः भवन्ति तेषां कृते प्रबन्धसाहित्यं रचितम्। अनन्तरं ये मन्दाधिकारिणः भवन्ति तेषां कृते स्तोत्रसाहित्यं रचितं। स्तोत्रसाहित्यद्वारापि ते अद्वैतमेव ते उपदिशन्ति। समग्रतः शङ्कराचार्यस्य अद्वैतमतोत्कर्षः हि आसीत् तदानीन्तने काले तावान् यत् तन्मतविरोधः तन्मतसहकारः एव प्रज्ञापरिमापनतां भजते स्म। शङ्करभगवत्पादानाम् आविर्भावानन्तरं समग्र भारतीय दार्शनिक आध्यात्मिक सांस्कृतिक क्षेत्रे सर्वेषाम् अनन्तरकालिकानां पक्षे भगवत्पादानाम् अनुसरणं, पक्षे च तेषां विरोधकरणम् इति द्वयी गतिरेव अवशिष्टा आसीत्। इत्युक्ते तेषाम् अतिविशिष्टप्रभावः पुनः प्रकारान्तरेण प्रतिपादयितुं नापेक्षितः। अत्युच्चकोटिकस्य विद्वद्धौरेयस्य आदिशङ्कराचार्यस्य अद्वैतदर्शनेन प्राणिमात्रे न केवलं प्रज्ञापरिष्कारः साधितः, प्रत्युत उत्कृष्टनिरपेक्षशान्तिप्रकाशः अपि प्रत्यात्मनि उद्भासितः। सहैव अनेकभेदात्मिका बुद्धिः अपि तेन उपशामिता। तात्कालिके किं वा प्रतियुगीने भारते तेन दार्शनिके, सामाजिके, सांस्कृतिके च वैविध्यप्रपञ्चमात्रे समन्वयकरी दृष्टिः संवर्धिता, साधिता च जीवनातीतैः लेखनशास्त्रार्थमठस्थापनादिभिः स्वोत्कृष्टकृत्यैः तेन सनातनगौरवेण शङ्कराचार्येण एकता भारतीया। एकान्ते सुखमास्यतां परतरे चेतः समाधीयतां, पूर्णात्मा सुसमीक्ष्यतां जगदिदं तद्बाधितं दृश्यताम्। नारायणदत्तमिश्रविहितं वार्तावली वृत्तं DD news. आज दही बड़ा खाने का मन है। वाह क्या स्वाद! असली स्वाद तो MDH दही वड़ा रायता मसाले से ही आता है। यकीन है खुद पर, खुद पर है नाज। सुनती हूँ अपने मन की आवाज, कभी शर्मीली तो कभी हूँ जाबाज। रुकना मेरी आदत नहीं, थमना मेरी चाहत नहीं। मैं हूँ नारी, यही मेरा अंदाज। हर जिम्मेदारी मैं बखूबी निभाती हूँ। वोट दे प्राउड वोटर कहलाऊंगी। पूरे देश संग चुनाव का पर्व मनाऊंगी। जिन्होंने यूज किया है वो जानते हैं असली हींग का स्वाद। MDH super हींग, शुद्धता का असली तड़का। MDH। मेरे पापा का लाखों का हेल्थ इंश्योरेंस क्लेम पूरा रिजेक्ट हो गया। फिर मुझे पॉलिसी बाजार के क्लेम समाधान दिवस के बारे में पता लगा, जिसमें हेल्थ इंश्योरेंस कंपनी ने क्लेम रिव्यू करके अप्रूव कर दिया और क्लेम का सारा पैसा हमारे अकाउंट में आ गया। पॉलिसी बाजार पे 1 करोड़ का हेल्थ इंश्योरेंस सिर्फ 390 रुपए महीने से शुरू। जीरा से प्यास बुझाए, डाइजेशन के लिए मस्त, शरीर में नमक पानी का बैलेंस बनाए। सिप सिप जीरा सिप जीरा सिप MDH का जल्दी और जीरा सिप जीरा सिप जीरा सिप। अल्पविरामात् परं पुनरपि समेषां स्वागतम्। अधुना वृत्तप्रस्तुतेः अनन्तरम् अग्रे सरामः अथ वार्तावल्याः तृतीया प्रभागं प्रति प्रविशामः। एतस्मिन् हि प्रभागे संवादाय कः विद्वान् अस्ति समाहूतः संवादार्थम् इति ज्ञातुम् आयान्तु अवलोकयामः तृतीयान्तर्वर्ती साक्षात्काराङ्कनम् एतत् क्रमिकम्। प्रियदर्शकाः नमस्कारः। अद्य दृष्ट्या अस्मत्समक्षं राजते कोल इंडिया लिमिटेड् इत्यस्य समवायस्य IICM इत्यस्मिन् विभागे अभियन्त्रिरूपेण कार्यरतः दिव्यसानुपाण्डेयवर्यः। दिव्यसानुवर्य, वार्तावल्यां भवतः स्वागतमस्तु। धन्यवादः। वस्तुतः अभियन्त्रिरूपेण कश्चन जनः, नाम संस्कृतं न अधीतवान् यः पूर्वं, सः कथमिव संस्कृतक्षेत्रे नाम संस्कृतज्ञाने स्निग्धमनाः जातः? यतोहि शैशव एव मम माता मां संस्कृतं पाठितवती। माहेश्वरसूत्राणि, पाणिनिसूत्राणि, शब्दरूपाणि, धातुरूपाणि, वाक्यानाम् अभ्यासः। तदनन्तरं गणितेन विज्ञानेन साकमेव विद्यालये अपि द्वादशीकक्षापर्यन्तम् अहं संस्कृतम् अध्यगीषि। तदनन्तरं मम अभियान्त्रिकी अध्ययनकाले समयं प्राप्य अध्ययनात् परं संस्कृतनाटकानां काव्यानां च अध्ययनं मया कृतं। यतोहि मम शिक्षाक्षयं न यायात् इति विचिन्त्य मया एवं तथा कृतं। तस्मात् संस्कृते काचित् गतिः वर्तते। नाम एतदर्थं कश्चन गुरुः अपि भवता लब्धः? मम माता एव मम आद्य गुरुः वर्तते। तदनन्तरं विद्यालये जनैः पाठितं। पुनः तत्र शास्त्रेषु अपि तत्र गुरवः सन्ति ये मां पाठितवन्तः, विशेषतः शुक्लयजुर्वेदे तत्र। नाम एतदर्थं विशिष्टः समयः निष्कासितः? हा, अध्ययनात् परम्। अस्तु, अध्ययनात् परं। नाम पारम्परिकं संस्कृतम् अध्ययनमपि? न, पारम्परिकं तु न जातं वर्तते। अस्तु, इदानीं संस्कृतमपि तत्र विश्वविद्यालये पठति? हा, तत्र कार्येण साकमेव मया संस्कृते परास्नातकं कृतमस्ति। तदनन्तरम् इदानीं शोधकार्येपि प्रवृत्तः संस्कृतेनैव। तस्मिन् विशेषे समये, विशिष्टे समये सरलं संस्कृतं, कठिनं संस्कृतम्, एवं नाम एवं विधः संवादः भवति, कदाचित् विवादः अपि जायते तत्सम्बद्धः एतत्सम्बद्धः। तर्हि अहं ज्ञातुकामः यत् कश्चन अभियन्त्रिविशेषः संस्कृतं यदा नाम पठति, अधीतपूर्वः यदा जायते, तर्हि तस्य मनसि ईदृशान् विचारान् श्रुत्वा नाम कः विचारः उत्पन्नः भवति? सरलं संस्कृतं वा कठिनं वा एतत् विचारमेव वस्तुनिष्ठं नास्ति। यतोहि यत् किञ्चित् न ज्ञातमस्ति तत् सरलतरमपि काठिन्यं भजते, यत् किञ्चित् ज्ञातं वर्तते तत् कठिनतरमपि सरलताम् आप्नोति। तस्मात् उक्तं हि किम् अभ्यासस्य दुष्करं। तस्मात् शास्त्रस्य व्याकरणस्य च कस्याश्चिदपि भाषायाः यदि तत्र गतिः भवेत् तर्हि तत्र तस्याः भाषायाः व्याकरणस्य, तस्याः भाषायाः शास्त्राणाम् अभ्यासः तु करणीय एव। तस्मात् सारल्यस्य नाम्नि तत्र विवादः न स्यात्। आदौ तु सरलाभ्यासेन चलति, परन्तु तदनन्तरं व्याकरणाभ्यासः करणीय एव। तस्मात् वयं पश्यामः यत् विद्यालयेषु षष्ठीकक्षायामपि तत्र पदानि चित्वा मञ्जूषातः रिक्तस्थानपूर्तिः पृच्छ्यते, पुनः द्वादशीकक्षायामपि तथैव पृच्छ्यते, सैव क्रमः वर्तते। पुनः तत्र भौतिकशास्त्रं गणितशास्त्रं द्वादशीकक्षापर्यन्तम् अधीत्य छात्रेषु तेषु तेषु विषयेषु यादृशी गतिः भवति, तादृशी गतिः द्वादशीकक्षापर्यन्तं तथा संस्कृतम् अधीत्य प्रायः न भवति। किम् एतत् सरलसंस्कृतस्यैव तत्र फलमस्ति न परिणामः वर्तते न वा इति तु निश्चयेन न कथितुं पारयामः, परन्तु तत्र स्तरीयं ज्ञानं भवेत्, तत्र पाठ्यक्रमः स्तरीयः स्यात्, येन द्वादशीकक्षापर्यन्तमपि संस्कृतम् अधीत्य तत्र बोधः स्तरीयः स्यात्। संस्कृतम् अधीतुं, संस्कृतेन व्याहर्तुं तत्र महाकवीनां तत्र अध्ययने जनाः रताः भवेयुः, तावत् आवश्यकं वर्तते। तस्मात् सरलं नाम कठिनं नाम इति तु अभ्यासस्य विषयः। अभ्यासेन कठिनतरमपि तत् मूल्यं सरलताम् आप्नोति। वस्तुतः भवान् तु सुष्ठु संस्कृतं भाषते, अथ मया ज्ञातं, वस्तुतः मया अनुभूतं, दृष्टमपि श्रुतमपि यद् भवान् तु संस्कृते नाम काव्ये अपि तथैव प्रीतिमान् अस्ति, स्वयमपि कविः अस्ति, काव्यं करोति, पद्यं निर्माति इति रचयति। तर्हि अहं तथाविधं नाम विषयमेव अत्र प्रश्नरूपेण उपस्थापयामि यत् छन्दो विषये नाम का तत्र मतिः भवति? या संस्कृते तु कथितमेव तद्दोषौ शब्दार्थौ सगुणौ अनलङ्कृति पुनः क्वापि। तस्मात् तत्र छन्दसि अपि भूयात्, वृत्तेऽपि भूयात्, तत्र गद्यमपि काव्यत्वं भजते संस्कृते। पुनः तत्र छन्दसा युक्तं काव्यं तु बहु मनोहरं भवति। तस्मात् तु वृत्तयुक्तं काव्यं मह्यम् अतीव रोचते। तर्हि नाम किञ्चन छन्दः अथवा नाम किञ्चन वृत्तम् आश्रित्य भवान् तत्र पद्यं श्रावयितुम् अर्हति संस्कृतेन? एतानि बहूनि सन्ति, परन्तु कुत्रचित् तत्र रेलस्थानके भारवाहकभ्रातुः कृते मया लिखितमासीत्, अहो परेषामतिभारमेष वहन् श्रमस्वेद जलेन चार्द्रः विभाति धर्माचरणे व्रतीव परोपकाराय तपस्तपनीयः। एवं तत्र मम मनसि एव तत्र समागतः आसीत् तत्र तं भारवाहकं दृष्ट्वा। कः भावः विशेषः सरलसंस्कृतेन भवान् अत्र विषयतु? परेषामपि अतिभारं वहन् एषः भारवाहकः स व्रती इव ऋषिः इव भाति, हा, अन्येषां परोपकाराय तथा मम मनसि विचारः समागतः आसीत्। संस्कृतम् अथ प्राकृतं नाम द्वयोः भाषयोः कतरत् नाम प्राचीनतरं कतरत् प्राचीनं वा एतस्मिन् विषये नाम जनाः तत्र विवदमानाः भवन्ति। तर्हि यतोहि भवान् स्वयमेव संस्कृतं नाम इदानीं तु अधीतवान्, तर्हि काव्यमपि लिखति, तर्हि संस्कृतप्राकृतभाषयोः नाम वैषम्यं यद्भवति अथवा अधिकं साम्यं यद्भवति तदाश्रित्य भवान् किं निरूपयितुम् अर्हति यत् संस्कृतप्राकृतयोः मध्ये कः सम्बन्धः? संस्कृतप्राकृतयोः मध्ये तु सनातनसम्बन्धः वर्तते, तत्र बाधः न वर्तते। पश्यतु तत्र सर्वेषामपि प्रायः महाकवीनां कार्येषु नाटकेषु संस्कृतेन साकं तत्र प्राकृतमपि लसति। एकतः शकुन्तला प्राकृतेन गिरा व्याहरति, ततः दुष्यन्तः संस्कृतेन उत्तरति, तयोश्च अनुरागः जायते। हा, एषा अस्ति संस्कृतप्राकृतयोः परम्परा, तत्र सनातनत्वं वर्तते। पुनः प्राकृतव्याकरणं यदि वयं पश्यामः हेमचन्द्रस्य, तत्र हेमचन्द्रस्य प्राकृतव्याकरणे तत्र लिखितम् अस्ति शेषं संस्कृतवत् सिद्धम्। हा, ततः एव प्राप्यते यत् प्राकृतभाषायाः व्याकरणे यानि पदानि तत्र अवशिष्टानि सन्ति तानि शेषभूतानि पदानि संस्कृतवत् सन्ति, संस्कृतवत् सन्ति। तस्मात् संस्कृतप्राकृतयोः तत्र कोऽपि विवादः न स्यात्, तत्र बाधः एव न वर्तते। ऊर्जाक्षेत्रे भवान् कार्यं करोति, तर्हि तत् सम्बद्धम् अनुभवम् अहं ज्ञातुकामः यत् संस्कृतेन भवान् योजयति यदि ऊर्जाक्षेत्रं तर्हि अथवा विज्ञानक्षेत्रं वा, तर्हि किमपि विशिष्टम् अनुभवं भवान् अर्जितवान् संस्कृतज्ञानात् परम्? तत्र ऊर्जाक्षेत्रे वयं पश्यामः यत् शुक्लयजुर्वेदे एव तत्र ईशावास्यमिदं सर्वं यत् किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीथाः, तत्र त्यागपूर्वकं तत्र सस्टेनेबल् डेवलप्मेण्ट् यत् किञ्चित् कथ्यते तस्य मूल्यानि सर्वाणि तत्र अस्माकं संस्कृतस्य साहित्ये वर्तते। तस्मात् तत्र विज्ञानं तु संस्कृते सर्वत्र लसति, एवं मया दृश्यते। आधुनिकः भवान् अथ संस्कृतज्ञः अपि, तर्हि अहं ज्ञातुकामः यत् संस्कृतम् इतोपि नाम अग्रे कथमिव प्रवर्धनीयम् इत्यस्मिन् विषये भवत् कः विचारः कः? आदौ श्रद्धा भवेत्, तदनन्तरं संस्कृतस्य अभ्यासः आवश्यकः, व्याकरणस्य अभ्यासः आवश्यकः, शास्त्राणाम् अभ्यासः आवश्यकः। तेन साकं तु संस्कृतेन जनाः व्याहरेयुः। संस्कृतव्यवहारेण संस्कृतस्य इतोपि संवर्धनं भविष्यति। श्रद्धा आवश्यकी वर्तते, अलं श्रद्धया तथा न भविष्यति। सत्यम्। अत्र भवता विशिष्टः समयः अस्मदर्थं निष्कासितः महोदय। वस्तुतः अहं दर्शकपक्षतः अथ स्वदलपक्षतः भवते धन्यवादान् समर्पयामि। नमो नमः। धन्योऽस्मि। पाव भाजी को फेवरेट बनाता है MDH पाव भाजी मसाला। MDH पाव भाजी मसाला। MDH बनाए पाव भाजी लाजवाब। MDH। हाय मॉम, फिर से शॉपिंग? बाबूजी आपने इसे बिगाड़ के रखा। लिमिट में करो तो कुछ बुरा नहीं होता है। बिना लिमिट शॉपिंग करेगी आपके कार्ड पे हेड ऑन जो है। मैंने तो कार्ड पे लिमिट सेट कर दिया। अच्छा, इसके फायदे ये हैं कि रिस्क कम हो जाता है और अगर फ्रॉड भी हुआ तो तुरंत बैंक को बोल दीजिए, नुकसान कम। दादू नेक्स्ट टाइम ये pink dress. You are the limit. Limit तो सेट है। RBI कहता है जानकार बनिए, सतर्क रहिए। आधे बाउल दही में 4 चम्मच MDH चटनी पुदीना मसाला डाला, स्टर करो, पुदीना चटनी तैयार। MDH चटनी पुदीना मसाला। शुक्ला बता रहा था आपके बाबूजी ने जायदाद का कुछ हिस्सा नौकर के नाम कर दिया। अब नौकर हर काम अपना घर समझ के करेगा। समरकूल, जो हर दिल करे कबूल। अब तक टेस्टी राजमा बनाना नहीं आया। बिना MDH rajma masala के टेस्टी राजमा कैसे बनेगा? MDH rajma masala क्या स्वादिष्ट राजमा बनाए। MDH। भवन्तः दर्शकाः सविशेषं निवेद्यन्ते अस्माभिः यत् कार्यक्रमाय स्वप्रतिक्रियाः अत्र प्रदर्शितेषु सङ्केतेषु अवश्यं प्रेषयन्तः भवन्तु, यतः भवदीयाः प्रतिक्रियाः नः सततं प्रेरयन्ति। अधुना च समयः आगतः अङ्कसमाप्तेः। दर्शकाः प्रवर्तमाने एतस्मिन् ग्रीष्मकाले आत्मानं संरक्षन्तां, निरोगाः च सन्तिष्ठन्ताम्। एवमेव सदा सर्वदा सर्वथा च वार्तावल्याम् अनुरक्ताः सन्तु भवन्तः। तावद् आगामिनि अङ्के सर्वं नूतनम् आदाय पुनः उपस्थास्यामः। भवेत् तावत् शुभं मङ्गलं। नमो नमः। मनोबुद्ध्यहङ्कार चित्तानि नाहं न च श्रोत्रजीवे न च घ्राणनेत्रे न च भरोसा सिर्फ तेजी से नहीं, बना है सटीक खबरों से। दावे नहीं, दिखाते हैं तथ्य, दिखावा नहीं, चुनते हैं सच। दस्तक, सनसनी की नहीं, खबरों की देते हैं हम। यही है रिश्ता आपका हमारा, बना है अटूट भरोसा वर्षों की मेहनत से। डीडी न्यूज, भरोसा सच का। ये भरोसा और हो रहा है गहरा, क्योंकि आपका अपना चैनल अब है नए तेवर और नए कलेवर में। राजस्थान, अलवर जिले में भारत निर्वाचन आयोग की एक टीम